ॐ अहम् रुद्रेभिर्वसुभिश्च राम्यहमा आदित्यैरुत विश्वदेवैः अहम् मित्रावरुणो भाविभर्म्यहमिन्द्राग्नी अहमश्विनो भा अहम् सोममाहनसम् बिभर्म्यहम् त्वष्टा आरभुतपूषणम् भगम् अहम् दधा मित्रविडम् हविष्मते सुप्राव्ये ए गजमानाय सुन्वते अहम् राष्ट्री सङ्गमनी वसूनाम् चिकितुषी प्रथमा जज्ञिजानाम् ताम् मा आदेवाव्यदधुः पुरुत्रा भूरिस्थात्राम् भूर्या आवेशजन्तीम् मजासो अन्नमत्तिजो विपश्यति गः प्राणिति ग ईं शृणोत्युक्तम् अमन्तवो मान्त उपक्षिगन्ति श्रुधि श्रुतः श्रद्धिवन्ते वदामि अहमेव स्वजमिदम् वदामि जुष्टम् देवेभिरुतमारुषेभिः यम् कामजेतन्तमुग्रम् कृणोमि तम् ब्रह्माणन्तमृषिम् तम् सुमेधाम् अहम् रुद्राय धनुरातनोमि ब्रह्मद्विशेषरवेहन्तवा अहम् जना आगसमदम् कृणोम्यहम् जावा आपृथिवी आविवेश अहम् सुवे पितरमस्य मूर्धन्ममजो निरप्स्वा अन्तः समुद्रे ततो वितिष्ठे भुवनानु विश्वोतामोन्द्याम् वर्ष्मणोपस्पृशामि अहमेव वात इव प्रवाम्यारभमाणा भुवनानि विश्वा परो दिवा पर एना पृथिव्यैत